ईश्वर परमः कृष्ण सच्चिदानंद विग्रह अनादिरादिर्गोविन्द सर्वकारण कारणम् चिन्तामणि प्रकरसद्मसुकल्पवृक्ष लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मीश श्रशतसम्भ्रमसेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि। वेणुं क्वनन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुजसुन्दराङ्गं कन्दर्पकोटिकमणीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यान्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि। पन्थास्तु कोटिशतवत्सरसम्प्रगाम्यो वायोरथापि मनसो मुनिपुङ्गवानं सोऽप्यस्ति यत्प्रपदसिं नियविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि। एकोऽप्यसौ रचितं जगदण्डकोटिं यक्चक्तिरस्ति जगदण्डचयाय दन्तः अन्दान्तरस्थ परमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि। यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषः सूक्तैर्यमेव निगमपरिचयस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसप्रतिभाविताभिस्ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाञ्जनचुरितभक्तिविलोचनेन सन्ताः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि। रामादिमूर्तिषु कलनियमेन तिष्ठान् नानावतारमकरोत् भुवनेषु किन्तु कृष्णा स्वयं समभवत् परमापुमन्यो गोविन्दमादिपुरुषं तमहं भजामि। यस्य प्रभवतो जगदण्डकोटि कोटिषु वशिषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशीषभूतं गोविन्दमादिपुरुषं तमहं भजामि। माया हि यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषयवेदवितायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसात्मतया य प्राणिनं प्रतिफलं स्मरतम् उपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि। गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेशहरिधामसतेषु तेषु कीर्ति प्रभावनिशयविहितश्च येन गोविन्दमादिपुरुषं तमहं भजामि। सृष्टिस्थितिप्रलयसाधनशक्तिरेका ध्यायेव यस्य भुवनानि विभाति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा दधिविकारविशेषयोगात् सञ्जायते न हि तथा प्रतिघैस्तु हेतु यशम्भुतामपि तथा समुपैति कार्यात्
गोविन्दमादिपुरुषं तमहं भजामि दीपाश्रे वै दशान्तरमभ्युपेत्य दीपायते विविधहेतुसमानधर्म यस्तदृगे वै च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कर्णनर्णवजले भजति स्म योगा निद्रामनन्तं जगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परं स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमथावलम्ब्य जीवन्ति लोमविलज जगदण्डनाथ विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यथाश्म सकलेषु निजेषु तेज स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भा द्वन्द्वे प्रणामसमयेश गणाधिराजः विघ्नं विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुद्दिशश्च कालस्तथात्ममनसैति जगत्त्रयाणि यस्माद्भवन्ति वै भवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यक्षक्षुरेश सविता सकलग्रहाणं राजा समस्तसुरमूर्तिरशेषतेजः यस्यज्ञब्रह्मति संवृत्तकलाचकर गोविन्दमादिपुरुषं तमहं भजामि धर्मोत्थपापरिचयश्रुतयस्तपांसि ब्रह्मादिकीर्तपदगावधयश्च जीवः यद्दत्तमात्रवैभवः प्रकटप्रभाव गोविन्दमादिपुरुषं तमहं भजामि यस्त्विन्द्रगोपमथवेन्द्रमहोस्वकर्म बन्धानुरूपफलभाजनमातनोति कर्माणि निर्धति किन्तु च भक्तिभाजं गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहज प्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावै सञ्चिन्त्य तस्य सदृशं तनुमापुरेति गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ता परमपुरुषा कल्पतर्वो द्रुमा भूमिर्चिन्तामणिगणमयितोऽयममृतं कथागानं नाट्यं गमनम् अपि वांसि प्रियसखी चिदानन्दं ज्योति परमपि तद् अपि च सयात्याशिरभति श्रावती सुरभैश्च सुमहान् निमेषदाख्यो वव्रजति नहि यत्रापि समय बाजे श्वेताद्वीपं तमहं इह गोलोकमृतियं वेदान्तस्ते सन्तः क्षितिविरलचराकटिपये हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। Hare Krishna. If you like this video, please subscribe to our channel and do not forget to hit the bell icon. If you would love to help contribute to our next project, you can donate by clicking this button. So keep on watching more videos to have super blissful life. Stay tuned.